एम आकाशवाणी। संप्रति वार्ताः श्रूयन्ताम् प्रवाचकः गणेश हेगडे। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी उक्तवान् यत् सः शंघाई सहयोग संघटनस्य विस्ताराय सामयिक क्षेत्रीय अन्ताराष्ट्रिय विषयाणां विमर्शनाय अथ संघटनस्य सहयोगि देशानां मध्ये पारस्परिक लाभदायक सहयोगस्य दृढीकरणाय च प्रतिबद्धः अस्ति। अद्य नवदिल्ल्यां केन्द्रीय गृहमन्त्रिणः अमितशाहस्य समुपस्थितौ केन्द्रसर्वकारस्य असमसर्वकारस्य अथ असमराज्यस्य पञ्चविद्रोहिसमूहानां मध्ये त्रिपक्षीय शान्तिपत्रे हस्ताक्षराणि भविष्यन्ति। केन्द्रीयः परिवहनराजमार्गमन्त्री नितिनः गडकरी राजपरिवहनव्यवस्थायाम् अथ राजमार्गेषु च प्रदूषणनियन्त्रणाय वैकल्पिक पर्यायपक्षेष् बलं दत्तवान्। संयुक्त विश्वविद्यालय प्रवेश परीक्षायाः परिणामः अद्य रात्रौ दशवादने समुद्घोषयिष्यते। प्रधानमंत्री नरेन्द्र मोदी अद्य अभियंत्र दिवसोपलक्ष्ये अभियंतृभ्यः शुभकामनां दत्तवान्। अपि च क्रीडावार्तासु विनेश फोगाटः विश्व मल्लक्रीडा स्पर्धायां पदकद्वयं विजित्य प्रथमा भारतीया माल्लवी रूपेण संस्थापिता। महिला क्रिकेट स्पर्धायां भारत इंग्लैंडयोः मध्ये क्रीड्यमानायाः 20-20 क्रिकेट क्रीडा श्रृंखलायाः तृतीया अंतिमा च स्पर्धा अद्य समायोजयिष्यते। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादञ्च यथासमयं प्रक्षालयन्तु। प्रधानमंत्री श्री नरेन्द्र मोदी शंघाई सहयोग संघटनस्य सम्मेलने भागं गृहीतुं दिनद्वयस्य यात्रायाम् अस्ति। सः अद्य सायंकाले उज्बेकिस्तानस्य समरकन्दं प्राप्स्यति। तत्पूर्वं प्रधानमंत्री नरेन्द्र मोदी स्वप्रस्थानवक्तव्ये उक्तवान् यत् सः शंघाई सहयोग संघटनस्य विस्ताराय सामयिक क्षेत्रीय अन्ताराष्ट्रिय विषयाणां विमर्शनाय तथा संघटनस्य सहयोगि देशानां मध्ये पारस्परिक लाभदायक सहयोगस्य दृढीकरणाय च प्रतिबद्धः अस्ति। सः उक्तवान् यत् सः समरकन्दे उज्बेकिस्तानस्य राष्ट्रपतिना सह मेलयितुम् उत्सुकः अस्ति। अस्मिन् समये प्रधानमन्त्री श्री नरेन्द्र मोदी 18-2000 वर्षे राष्ट्रपतेः मिर्जियोयेवस्य भारतयात्रामपि स्मृतवान्। अस्मिन् अवसरे प्रधानमन्त्री अन्य नेतृभिः सहापि द्विपक्षीय मेलनं करिष्यति। विदेश सचिवः श्री विनय मोहन क्वात्रा स्ववक्तव्ये उक्तवान् यत् श्रीमोदी श्वः सम्मेलनस्य प्रतिबन्धित सत्रे अथ विस्तारित सत्रे भागं ग्रहीष्यति। श्री क्वात्रा अवदत् यत् अस्मिन् सम्मेलने स्थानीय क्षेत्रीय अन्ताराष्ट्रिय विषयैः सह संघटनस्य विस्ताराय तथा क्षेत्रेष् सुरक्षास्थितेः सुदृढीकरणाय च विचारविमर्शस्य सम्भावना अस्ति। सः अवदत् यत् क्षेत्रेष् सम्पर्ककल्पने व्यापारपर्यटनयोः संवर्धने भारतस्य सहयोगः अस्ति। सममेव सः योजितवान् यत् सम्मेलनेऽस्मिन् प्रधानमन्त्रिणः भागग्रहणं बहु महत्वपूर्णम् अस्ति, यतः आरम्भतः एव भारतम् अस्य संघटनस्य सहयोगी अस्ति। सः उक्तवान् यत् सम्मेलने समरकन्द घोषणाविषये अपि च अन्य महत्वपूर्ण विषयेष् अन्तिमरूपरेखा निर्माणस्य सम्भावना वर्तते। ये च विषयाः शंघाई सहयोग संघटनस्य सदस्य देशानां सम्मुखे विचाराधीनाः सन्ति। विदेश सचिवः उक्तवान् यत् प्रधानमन्त्री सम्मेलने तरं उज्बेकिस्तानस्य राष्ट्रपतिना सह अथ अन्य नेतृभिः सह द्विपक्षीय वार्तां करिष्यति। सम्मेलनस्य सत्रद्वयं भविष्यति। प्रथमं तावत् प्रतिबन्धित सत्रं भविष्यति। अस्मिन् सत्रे केवलं संघटनस्य सदस्याः एव भागं ग्रहीष्यन्ति। द्वितीयं
सत्रम विस्तारित सत्रम भविष्यति। अस्मिन् विस्तारिते सत्रे पर्यवेक्षकाः आमंत्रित विशेष सदस्याः भागं ग्रहीष्यन्ति। संस्कृतवार्तायाः संस्करणमिदं इदानीं आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयं आकाशवाण्याः अन्तर्जालपटले www.newsonair.in इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अद्य नवदिल्ल्यां केन्द्रीय गृहमन्त्रिणः अमितशाहस्य समुपस्थितौ केन्द्रसर्वकारस्य असमसर्वकारस्य अथ असमराज्यस्य पञ्चविद्रोहिसमूहानां मध्ये त्रिपक्षीय शान्तिपत्रे हस्ताक्षराणि भविष्यन्ति। अस्मिन् अवसरे असमराज्यस्य मुख्यमन्त्री हिमन्त बिश्वा शर्मा, केन्द्रीय गृहमन्त्रालयः अपि च असमसर्वकारस्य वरिष्ठाधिकारिणः अपि उपस्थिताः भविष्यन्ति। राजमार्गमन्त्री श्री नितिनगडकरी अवदत् यत् दिल्ली देहरादूनयोः मध्ये नूतनस्य राष्ट्रिय राजमार्गस्य निर्माणं प्रवर्तमानम् अस्ति। एतत् राजमार्गं वर्षस्य अभ्यन्तरे भविष्यति। सः उक्तवान् यत् एषः राजमार्गः उभयोः नगरयोः मध्ये समयं दूरीं च न्यूनां करिष्यति। राजमार्गमन्त्री श्री नितिनगडकरी उक्तवान् यत् इनसाइट 2020 इति राष्ट्रिय संगोष्ठीं सम्बोधयन् सः उक्तवान् यत् आर्थिक नवाचार परकोपवेशने एतान् विचारान् प्रकटितवान्। श्री नितिनगडकरी संसूचितवान् यत् प्रवर्तमान शासनेन सम्यक् मार्गाः निर्मीयन्ते। एतस्मिन् क्रमे दिल्ली हरिद्वार राजमार्गः, दिल्ली चण्डीगढ राजमार्गः, दिल्ली श्रीनगर राजमार्गः अथ दिल्ली मुम्बई राजमार्गश्च सम्मिलिताः सन्ति। श्रीगडकरी न्यूनमूल्य परिवहनव्यवस्थायाः विषये अपि स्वविचारान् प्रकटितवान्। संयुक्त विश्वविद्यालय प्रवेश परीक्षायाः परिणामः अद्य रात्रौ 10 समुद्घोषयिष्यते। विश्वविद्यालय अनुदान आयोगस्य अध्यक्षः प्रोफेसर एम जगदेश कुमारः इमां सूचनां प्रदत्तवान्। राष्ट्रिय परीक्षा अभिकरणेन परीक्षा परिणामस्य घोषणा भविष्यति। इयं परीक्षा सम्पूर्ण भारते 950+ स्थानेषु अथ 9 विदेशीय स्थानेषु जुलाई मासस्य 15 दिनांकात् आरभ्य अगस्त मासस्य 30 दिनांक पर्यन्तं 600 सोपानेषु आयोजिता आसीत्। विश्वविद्यालय स्नातक पाठ्यक्रम सम्बद्धायाम् अस्याम् परीक्षायाम् 90,014,00,000 परिमिताः अभ्यर्थिनः पञ्जीकरणं कृतवन्तः आसन्। प्रधानमन्त्री नरेन्द्र मोदी अद्य अभियन्तृ दिवसोपलक्ष्य अभियन्तृभ्यः शुभाशयान् प्रदत्तवान्। ट्वीट सन्देशमाध्यमेन श्रीमोदी उक्तवान् यत् अस्माकं राष्ट्रं निपुणैः कुशलैः अभियन्तृभिः समृद्धम् अस्ति, यैः राष्ट्रनिर्माणे सहयोगमपि भवति। प्रधानमन्त्रिणा उक्तं यत् सर्वकारः अभियान्त्रिक शिक्षार्थं संरचना विकासाय नव महाविद्यालय निर्माणाय च कृतसंकल्पः अस्ति। श्रीमोदी उक्तवान् यत् अस्मिन् दिवसे राष्ट्रं श्रीमोक्षगुण्डं विश्वेश्वरय्यवर्यस्य योगदानं स्मरति। विनेश फोगाटः विश्वमल्लक्रीडास्पर्धायां पदकद्वयं विजित्य प्रथमा भारतीया माल्लवीरूपेण संस्थापिता। गतदिवसे सर्बियादेशस्य बेलग्रेड नगरे जायमानायां स्पर्धायां 53 किलोग्राम वर्गे पदकं जित्वा सा उपलब्धियं प्राप्तवती। राष्ट्रमण्डल क्रीडायाः 20-22 संस्करणस्य स्वर्णपदकविजेत्री विनेश फोगाटः यूरोपीयां स्वीडनदेशीयां माल्लवीं एम मालमग्रेनम् 8-0 इति अन्तरालेन पराजितवती। असौ 1921-2000 वर्षे कजाकस्ताने समायोजितायां स्पर्धायामपि पदकं विजितवती आसीत्। महिला क्रिकेट स्पर्धायां भारत इंग्लैण्डयोः मध्ये क्रीडमानायाः 20-20 क्रिकेट क्रीडा श्रृंखलायाः तृतीया अन्तिमा च स्पर्धा अद्य समायोजयिष्यते।